ॐ अथ श्री दशमहाविद्याकवचम्। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। आद्यायाः महाविद्याः सर्वाभीष्टफलप्रदम्। कवचस्य ऋषिर्देवी सदाशिव इतीरितः। छन्दोऽनुष्टुप् देवता च महाविद्या प्रकीर्तिता। धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐंकारः पातु शीर्षे मां कामबीजं तथा हृदि। रमाबीजं सदा पातु नाभौ गुह्यं च पादयोः। ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः। भगमाला सर्वगात्रे लिङ्गे चैतन्यरूपिणी। पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा। उत्तरे वैष्णवी पातु चन्द्राणि पश्चिमेऽवतु। महेश्वरी च आग्नेयां नैऋत्ये कमला तथा। वायव्यां पातु कौमारी चामुण्डा ईशकेवतु। इदं कवचमज्ञात्वा महाविद्यां च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि।